शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये. सर्वेभ्यो स्वागतम्. अधुना उद्घाटनं कर्तुम् आगतवान् डॉक्टर हित्लळ्ळि सूर्नारायण भट् महोदयः मञ्चे आगच्छतु इति प्रार्थये. तम् आनेतुं मम अग्रजः जगन्नाथ तम् आनयति इति प्रार्थये. अस्माकं भार्गवप्रकाशनस्य मुख्यस्तम्भः अस्ति अस्माकम् अग्रजः वेङ्कटेशण्ण. तम् आनेतुं चन्द्रशेखरमहोदयं प्रार्थये. भवान् अत्र अस्ति चेत् किञ्चित् धैर्यं भवति, अन्यथा वयं सर्वं स्थैर्यं नष्टा भवामः इति भयः अस्ति. अतः कृपया आगच्छतु. कार्यक्रमस्य निरूपणं कर्तुं विनयकुमार महोदयं प्रार्थये. गजानन पद्मार्कं गजाननमहर्निशम् अनेकदन्तं भक्तानाम् एकदन्तमुपास्महे. वागर्थाविव सम्पृक्तौ वागर्थप्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ. सर्वेभ्यः नमस्काराः. अद्य वयमत्र सम्मिलिताः स्मः विशेषकार्यक्रमेऽस्मिन्. विद्वान् बि वेङ्कटरामभट्टमहोदयानां 10अधिकशततमे जन्मदिवसे अद्य वयम् अत्र उपन्यासद्वयस्य विशेषकार्यक्रमे वयमत्र स्मः. अस्य कार्यक्रमस्य उद्घाटनसमारोहः इदानीं भवति.